नमो नमो महोदय। वयं सर्वे जानीमः एव जीवनकौशलविकासः इति अस्माकं पाठ्यमस्ति। जीवनं कर्तुम् इति सर्वेपि जीवनं कुर्मः एव न इति न, किन्तु जीवनं सफलतया कर्तुं जीवने साफल्यं साधयितुं के मार्गोपायाः सन्ति इति अस्माभिः पूर्वमपि चिन्तितमेव। तत्र अस्माकं भारतीयसनातनग्रन्थाः कथम् उपकुर्वन्ति अस्मान्, कथं मार्गं दर्शयन्ति अस्माकं कृते इत्यादिकं पूर्वमपि किञ्चित् चिन्तितमासीत् अस्माभिः। तत्रैव भगवद्गीतायाः साहाय्यं सामान्यतया इदानीं स्वीकुर्मः वयं। तत्र अद्य 16 अध्यायं किञ्चित् पश्यामः वयं। भगवद्गीतायाः 16 अध्यायः अस्ति दैवासुरसम्पद्विभागयोगः इति। दैवासुरसम्पद्विभागयोगः इति तत्र प्रथमः श्लोकः भवति। एवं कुर्मः अद्य एतस्य अध्यायस्य आरम्भे सर्वान् श्लोकान् सर्वेपि वयं पठामः। अहम् एकैकशः पृच्छामि, ते कृपया हस्तोत्तोलनम् इदानीं कुर्वन्तु। अहं हस्तोत्तोलनं दृष्ट्वा एकैकं पृच्छामि, श्लोकं पठन्तु, अत्र दृश्यमानं श्लोकं पठन्तु तावदेव। आम्, एल् के सबत महोदय। महोदय महोदय नमो नमः। नमस्ते। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। समीचीनम्, उत्तमं महोदय, धन्यवादाः। श्रीभगवान् उवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् इति एतस्य अध्यायस्य प्रथमः श्लोकः अस्ति। 16 अध्यायः दैवासुरसम्पद्विभागयोगः इति नाम। दैवासुरसम्पद्विभागयोगः इत्युक्ते कः अर्थः इत्युक्ते दैव असुर सम्पत् विभागयोग इति एवं सामान्यतया वयं वदामः। अर्थः कः, कोऽपि वक्तुं शक्नोति वा? दैवासुरसम्पद्विभागः अथवा विभागयोगः इति अर्थं कोऽपि वक्तुं शक्नोति? आं, गुरुमूर्ति महोदय। देवत्वम् असुरत्वं तस्य विभागं कुर्मः। हा, विभागं कुर्मः। देवत्वम् अर्थात् अस्मिन् मनसि एव, अस्मिन् जीवने एव अस्माकम् एव देवत्वमस्ति, असुरत्वमस्ति। देवत्वं कः, असुरत्वं कः इति विभागं करोति। समीचीनं समीचीनं। हा, तर्हि एवं वक्तुं शक्नुमः। उत्तमं महोदय, बहु सम्यक् उक्तवान्। दैवत्वं पुनः असुरत्वम् इति भवति। कुत्र भवति इति चिन्तयामः चेत् अस्माकं जीवने, हा, अस्माकं जीवने एव भवन्ति खलु एतत् सर्वमपि। दैवत्वमपि अस्माकं जीवने अस्ति, असुरत्वमपि अस्ति इति। कथम् इत्युक्ते इदानीम् आरम्भे एतस्य अध्यायस्य नाम्नः चिन्तनं कुर्मः चेत् दैवासुरसम्पद्विभागः इति अस्ति, विभागयोगः इति। दैवी सम्पद् पुनः आसुरी सम्पत् इति सम्पद्द्वयं वयं चिन्तयितुं शक्नुमः। दैवी सम्पत् इत्युक्ते किं भवितुमर्हति इत्युक्ते कीदृशगुणाः, उत्तमगुणाः, सद्गुणाः, डिवैन् क्वालिटीस् इति वदामः, तद् भवितुमर्हति। डिवैन् क्वालिटीस्, तादृशगुणाः, सद्गुणाः किं कुर्वन्ति इत्युक्ते अस्मान् स्वातन्त्र्यं प्रति नयन्ति, नाम मनश्शान्तिं यच्छन्ति। स्वातन्त्र्यम् इत्युक्ते केवलं देशस्य स्वातन्त्र्यम् इति न, सम्पूर्णशरीरात् आत्मनः कृते स्वातन्त्र्यं भवितुमर्हति। अथवा चिन्तनाः भवन्ति, चिन्तनादिकं भवति, तर्हि दुष्टचिन्तनादिकं यानि भवन्ति तेभ्यः अस्मान् बहिर्नयन्ति। अथवा यद् मनसि यः क्लेशः अस्ति, समस्याः सन्ति, कष्टानि सन्ति जीवने, तेभ्यः सर्वेभ्यः अपि अस्मान् बहिः नयन्ति इति तथा वक्तुं शक्नुमः। तदर्थं तान् गुणान् वयं दैवी सम्पत् इति वक्तुं शक्नुमः, आह्वातुं शक्नुमः। इतोपि एकः गुणः भवति आसुरी सम्पत् इति नाम्ना। सः गुणः कीदृशः इत्युक्ते दुर्गुणः इति वदामः वयं। यथा दुर्गुणः इत्यत्र नाम असुरः इत्युक्ते कः? असुरः इत्युक्ते डीमन् इति कथयामः। तर्हि डीमनिक् टेण्डेन्सीस् इति कथयामः वयम्। आसुरी सम्पत् केन्द्रितः गुणः भवति खलु, नाम आसुरी गुणः भवति, आसुरः गुणः भवति, सः गुणः इति नाम दुर्गुणः। एते दुर्गुणाः किं कुर्वन्ति, अस्मान् कुत्र नयन्ति? एते अस्मान् संसारसागरं प्रति नयन्ति, अस्माकं मनसि क्लेशम् उत्पादयन्ति। पुनः तावदेव न, अस्माकम् अभिवृद्धिः न। अत्र किं भवति इत्युक्ते अधः पतनं भवितुमर्हति इति। अतः दैवी सम्पत् पुनः आसुरी सम्पत् इति सामान्यतया चिन्तनं भवितुमर्हति अस्माकम्। एतद् सर्वम्, एतद् गुणद्वयमपि अथवा सम्पद्द्वयमपि सर्वेषु मनुष्येषु, सर्वेषु जीवेषु अस्ति। एतद् सर्वेपि वयं जानीमः। यः जन्म प्राप्नोति, यः कोऽपि प्राणिः भवतु जन्म प्राप्नोति, तस्मिन् एतद्द्वयमपि गुणद्वयमपि भवति, सद्गुणः दुर्गुणः। दैवी सम्पद् आसुरी सम्पत् इति कथयितुं शक्नुमः। अतः अस्मिन् अध्याये दैवासुरसम्पद्विभागयोगः इत्यत्र दैवगुणस्य पुनः आसुर नाम दैवी सम्पत् पुनः आसुरी सम्पत्, एवं द्वयोः मध्ये कः भेदः अस्ति इत्यपि ज्ञापयति एषः अध्यायः। तदर्थम् एषः अध्यायः वर्तते, दैवासुरसम्पद्विभागयोगः इति। तत्र आरम्भे प्रथमः श्लोकः अस्ति, तत्र श्रीभगवान् उवाच, सर्वे जानीमः वयं। श्रीकृष्णपरमात्मा वदति, कं वदति? अर्जुनं वदति। अर्जुनं वदति चेत् वयं किमर्थं शृणुमः?
अस्माकं दुर्गुणः खलु। यथा वयं सर्वे जानीमः एव, इदानीं प्रैवेसी इति कथयामः, प्रैवेसी नास्ति इति वदामः। प्रैवेसी इत्युक्ते किं भवति? स्वयम् इदानीम् आत्मना सह चिन्तनं भवति चेत्, अथवा अन्यजनैः सह वयं सम्भाषणं कुर्मः, तदानीम् उदाहरणं चिन्तयन्तु, अहं मम मित्रेण सह सम्भाषणं करोमि, तर्हि तृतीयः आगत्य पश्यति अथवा शृणोति चेत् कथं भवति? मनसि कश्चन भावः उदेति खलु अस्माकं मनसि, एषः किमर्थं शृण्वन् अस्ति, एतस्य मम मित्रेण सह सम्भाषणेन एतस्य कः सम्बन्धः अस्ति इति मनसि भवति वा न वा? तर्हि भगवान् श्रीकृष्णः इदानीम् अर्जुनं बोधयन् अस्ति, वयं सर्वेपि किमर्थं शृणुमः, वयं सर्वेपि किमर्थं पठामः? कोऽपि वक्तुं शक्नोति किमर्थम् अस्माभिः किमर्थं पठनीयं? यदि श्रीकृष्णः अर्जुनम् उक्तवान्, तर्हि तयोः द्वयोः मध्ये एषः संवादः अस्ति खलु। तयोः द्वयोः मध्ये प्रैवसी किञ्चित् स्यात्, पर्सनल् मैटर् इति वदामः वयं। न एतद् किम् इत्युक्ते केवलम् अर्जुनस्य एव न, पाण्डवानां विषये कौरवाणां विषये अस्ति, तर्हि तेषां फैमिली मैटर् एतत्। यतोहि युद्धस्य विषये वदन् अस्ति, फैमिली मैटर् अस्ति, तर्हि वयं किमर्थं मध्ये प्रविशामः? नरनारायणौ अर्जुन श्रीकृष्णौ नरस्य वदति इति चेत् अस्माकमपि वदति तदेव इति भावनया स्वीकुर्मः। एवं, हा, इतोपि कोऽपि किमपि वक्तुमिच्छति? श्रेष्ठजनानाम् अनुकरणं करिष्यामः इति चिन्तयित्वा तान् शृण्मः। मौसुमी भगिनी, यदा चरति श्रेष्ठस्तदनु अनुवर्तते। मौसुमी महोदय, डॉक्टर मौसुमी भगिनी, भवती म्यूट् अस्ति। महोदय, द्वैती सम्पत् मोक्षाय भवति, आसुरी सम्पत् बन्धनाय। मनुष्येन सद्गुणानां विकासः कर्तव्यः। अहङ्कारः, क्रोधः, लोभादयो त्याज्याः। दैवी गुणयुक्तः मनुष्य एवं सुख शान्ति मोक्षं च प्राप्नोति महोदय। एवम् अस्तु, एके दृष्ट्या चिन्तयितुं शक्यते, समीचीनं। हा, अस्माकं जीवने अपि प्रतिदिनं तादृशसमस्याः आगच्छन्ति। यदा अर्जुनः समस्यां पश्यति, तादृशसमस्या अस्माकं लौकिकजीवने अपि भविष्यति। अतः श्रीकृष्णस्य उपदेशः अस्माकं सहायं भवति। अस्तु, उत्तमं, समीचीनम्। अत्र भगवद्गीतायाः एकं वैशिष्ट्यं किम् इत्युक्ते, भगवद्गीता कीदृशी? भगवद्गीतायां प्रश्नः अस्ति, यथेष्टं प्रश्नाः सन्ति भगवद्गीतायां। किमर्थम् एवं, किमर्थं करणीयं, कः सः कः, तेन सह मम कः सम्बन्धः, मया किमर्थम् एवं करणीयं, युद्धं किमर्थं करणीयं, कौरवः किमर्थं नाशनीयाः, ते सर्वेपि किमर्थं वन्द्याः, एतत् सर्वम् एतादृशप्रश्नाः सन्ति, यथेष्टं प्रश्नाः सन्ति। तद्वदेव तस्यामेव भगवद्गीतायां सर्वेषां प्रश्नानाम् उत्तराणि सन्ति। इदानीमपि स एव प्रश्नः मम पुनः। तर्हि प्रश्नः कस्य आसीत्? प्रश्नाः सर्वेपि अर्जुनस्य प्रश्नाः आसन्। यतोहि अर्जुनः एव पृच्छति सर्वत्र। अत्र अर्जुन उवाच इति उक्त्वा प्रश्नः भवति। स एव वदति खलु, वेपथुश्च शरीरे मे रोमहर्षश्च जायते वदति अर्जुनः। मम पुरतः विद्यमानाः सर्वेपि मम बान्धवाः सन्ति, अतः मम अन्तः इदानीं कम्पः अस्ति, किमर्थं खेदः अस्ति, अहं सोढुं न शक्नोमि एतत् सर्वम् इति वदति अर्जुनः। प्रश्नाः सर्वेपि अर्जुनस्य, उत्तराणि अपि श्रीकृष्णस्य एव सन्ति। श्रीकृष्णस्य उत्तराणि भवन्ति, कृष्णं विहाय अन्यः कोऽपि उत्तरं न वदति। तर्हि प्रश्नकर्ता अपि एकः, उत्तरं वदति श्रीकृष्णः, सोऽपि एकः। तर्हि वयं किमर्थं मध्ये प्रविशामः इति पुनः प्रश्नः। उत्तरमपि तत्र भवति, केवलं तेषां प्रश्नाः अर्जुनस्य भवितुमर्हन्ति, उत्तराणि तानि सन्ति खलु केवलम् अर्जुनस्य कृते न, अर्जुनमुखेन अर्जुनद्वारा सम्पूर्णलोकस्य कृते उत्तराणि सन्ति। बोधनं भवति सम्पूर्णप्रपञ्चस्य कृते, केवलम् अर्जुनस्य कृते न। केवलम् अर्जुनस्य कृते चेत् श्रीकृष्णः एवम् अवदिष्यत्, किमिति अर्जुन, भवतः पुरतः विद्यमानाः कौरवाः भवतः बान्धवाः केवलं रक्तसम्बन्धे, किन्तु ते वन्द्याः किमर्थं? ते अधर्मे सन्ति। भवान् धर्मे अस्ति, भवान् एव धर्मः, ते सर्वेपि अधर्मे सन्ति। अतः धर्मः सर्वदापि विजयं प्राप्नोति, अधर्मस्य नाशः करणीयः, तदर्थं तेषां हननं भवता करणीयम् इति अवदिष्यत्। किन्तु एतान् श्लोकान् उपदिशति, किमर्थम्? अतः वदति इति न वदामः वयं, श्रीकृष्णः उपदिशति इति वदामः। उपदेशः अस्ति। उपदेशः इत्युक्ते कः अर्थः? उपदेशः इत्युक्ते यत्र अभिवृद्धिः आवश्यकी, यत्र मार्गदर्शनम् आवश्यकं, यत्र मार्गः दर्शनीयः, एषः एव समीचीनः मार्गः। एकं नगरं गन्तव्यमस्ति, तर्हि वयं वदामः, कश्चित् आगत्य पृच्छति, हरि ओं, तद् नगरं कथं गन्तव्यम् इति पृच्छति चेत् वयं, भवान् एवमपि गन्तुं शक्नोति, एवमपि गन्तुं शक्नोति। यदि अस्यां दिशि गच्छति तर्हि केवलं 25 किलोमीटर् भवति, अस्यां दिशि गच्छति चेत् 50 किलोमीटर् भवति इति वयं वदामः। उभयतापि गन्तुं शक्यते, लक्ष्यम् एकमेव भवति, गम्यम् एकं भवति, एकमेव नगरं, किन्तु मार्गद्वयं भवति। जीवनस्यापि तथैव मार्गद्वयमस्ति। सुकर्म इति वदामः, उत्तमं कर्म इति वदामः, धर्ममार्गः इति कथयामः। सः एकः मार्गः, द्वितीयः मार्गः भवति अधर्मः। तर्हि कः मार्गः समीचीनः, कः मार्गः असमीचीनः इति वक्तुं, बोधयितुं कश्चित् आवश्यकः खलु। वयं सर्वेपि शिशवः स्मः, भगवतः कृते वयं सर्वेपि शिशवः एव खलु। यतोहि भगवान् एव सर्वज्ञः, सर्वं जानाति, वयम् अतीव अल्पज्ञाः, वयं किं जानीमः, किमपि न जानीमः। वयं प्रपञ्चस्य सृष्टिः कथं भवति इत्येव न जानीमः। इदानीमपि वयं चिन्तयामः चेत् वैज्ञानिकदृष्ट्या इदानीमपि किं चलति, तत्र रिसर्च् चलति, सत्यं खलु। कश्चित् वदति बिग् ब्याङ्ग् जातम् इति वदति, कश्चित् अन्यः कश्चित् इतोपि अन्यथा वदति। एतत् सर्वं किमिति तस्य मतमस्ति, अभिप्रायः अस्ति, किन्तु एतत् सर्वं कः जानाति? भगवान् जानाति। अतः वयम् अल्पज्ञाः, सः सर्वज्ञः अस्ति।
सः भगवान् जानाति तस्य पुरतः वयं शिशवः इति कारणतः किं भवति अस्माकं दोषान् सः न गणयति तथा यथा माता शिशोः पालनं करोति शिशुः यदि कदाचित् क्रुद्धः भवति कदाचित् खेदेन वर्तते तस्मिन् समये किम् इत्युक्ते माता क्रोधं न प्रकटयति क्रोधः ईषत्कालं क्षणिकं कालं यावत् कदाचित् दर्शयेत् किमर्थं शिशुं प्रति मार्गं दर्शयितुं समीचीनं मार्गं दर्शयितुमेव सः क्रोधः भवति तस्मिन् काले अन्यथा एतत् किं शत्रुवत् न इति तद्वदेव भगवान् अपि किम् अस्मान् उत्तममार्गं प्रति नेतुं दर्शयितुम् एषः उपदेशः अस्ति अतः अर्जुनं वदति किं वदति निमित्तमात्रं भव सव्यसाचिन् इति वदति भवान् हे सव्यसाचिन् भवान् निमित्तमात्रं भवतु इति त्वं निमित्तमात्रं भव इति वदति भवान् भवन्तं पुरतः स्थापयित्वा श्लोकं अहं बोधयामि इति वदति यथा इदानीम् अस्माकं चलति साक्षात् भवद्भिः सह सम्भाषणं नाम साक्षात् पुरतः न भवति मध्ये सङ्गणकयन्त्रम् अस्ति तर्हि सङ्गणकयन्त्रम् अस्ति इत्युक्ते किं सङ्गणकयन्त्रम् अहं बोधयामि इत्यर्थः नास्ति सङ्गणकयन्त्रं निमित्तं भवति नाम माध्यमः भवति सङ्गणकयन्त्रद्वारा तद्वारा भवन्तः शृण्वन्तः सन्ति अतः भवतः सर्वान् उपदिशामः बोधयामः इति एवं सामान्यतया चिन्तनं कर्तुं शक्नुमः तद्वदेव भगवान् अपि अर्जुनद्वारा अस्मान् लोकं बोधयति इति अतः अत्र किम् इत्युक्ते अर्जुन श्रीकृष्णयोः संवादः भगवद्गीता अस्माभिः तदर्थं श्रोतव्या तदर्थं पठनीया तदर्थं चिन्तनीया तदर्थं तत्र विमर्शः करणीयः किमर्थम् इत्युक्ते केवलम् अर्जुनस्य पर्सनल् लैफ् न एतत् अस्माकं जीवनं सम्पूर्णलोकः एव अत्र तिष्ठति भगवद्गीतायाम् इति तदर्थम् अस्माभिः चिन्तनीयम् अतः दैवी सम्पद् आसुरी सम्पद् अर्जुने एव न कौरवेषु एव न पाण्डवेषु एव न महाभारतकाले एव न अपि तु इदानीमपि अस्मासु भवति सः गुणः इति तर्हि दैवी सम्पदः अभिवृद्धिः आसुरी सम्पदः नाशः कथं करणीयः इत्यादिकं भगवद्गीताद्वारा वयं ज्ञातुम् अवगन्तुं शक्नुमः इति तदर्थं दैवासुरसम्पद्विभागयोगः अस्माभिः पठनीयः इत्युक्ते केवलं कण्ठस्थीकरणम् एव उपविश्य कण्ठस्थीकरणम् इति न पठनीयः इत्युक्ते मनसा ज्ञातव्यः इति अध्यायः मनसा ज्ञातव्यः इत्यर्थः इति तदर्थं दैवी सम्पत्तिः इति सामान्यतया चिन्तितं नाम दैवी गुणः इति वयम् उक्तवन्तः दैवी गुणः इत्युक्ते कीदृशः यथा डिवैन् क्वालिटीस् इति चिन्तितम् अस्माभिः कीदृशं तर्हि डिवैन् क्वालिटीस् इत्युक्ते किं भवितुमर्हति तत्र कोऽपि वक्तुं शक्नोति वा डिवैन् क्वालिटीस् इत्युक्ते किं दैवी गुणः महोदय दैवी गुणः अभयं शौचं ज्ञानं दानं दमः यज्ञः स्वाध्यायः तपः आर्जवम् अहिंसा सत्य क्षमा दया इत्यादयः गुणाः दैवी सम्पदः भवन्ति महोदय समीचीनं सात्विकगुणः उत्तमं सात्विकगुणः धर्ममार्गेण नयनम् उत्तमं समीचीनम् उत्तमं तर्हि दैवी गुणः इत्युक्ते दैवी गुणेषु केषाञ्चित् अंशानां वयं चिन्तनं कर्तुं शक्नुमः यथा अभयम् इति अस्ति भीतिः नास्ति अभयम् इति वदामः दैवी गुणः भवति तर्हि भयं कस्य इति कस्मात् भयं व्याघ्रः आगतः इत्युक्ते व्याघ्रात् बिभेति इति वक्तुं शक्नुमः व्याघ्रात् भयमस्ति मम इदानीं व्याघ्रं दृष्ट्वा मम भीतिः भवति तदानीम् अहं वदामि वेपथुश्च शरीरे मे रोमहर्षश्च जायते इति अहम् अस्ति चेत् अहं वदामि तर्हि इदानीं ज़ू गतवान् अहं तदानीं तत्र ज़ू मेण्टेन् यः करोति ज़ू पालकः यः भवति सः वदति भवतः चिन्ता मास्तु अहम् अभयं दास्यामि भवतः कृते सः व्याघ्रः बहिरागत्य भवन्तं न खादति किमर्थं सः पञ्जरे अस्ति इति वदति तद्वा न अभयमित्युक्ते सम्पूर्ण अस्माकं जीवने धर्ममार्गे प्रवर्तनं यदि वयं धर्ममार्गे प्रवर्तामः अथवा धर्ममार्गे गच्छामः धर्ममार्गम् अनुसरामः धर्ममेव वयम् आश्रित्य जीवामः चेत् कस्मात् भयम् आवश्यकं कस्य भयम् आवश्यकं किं निमित्तम् आवश्यकं सत्यं खलु भयं कदा भवति यदा वयं दोषम् आचरामः तदानीं भवति कश्चित् कमपि अपराधम् आचरति तर्हि तस्य मनसि भयं भवितुमर्हति अहम् एवम् आचरितवान् अहं चौर्यं कृतवान् कदाचित् आरक्षकाः आगत्य मां गृह्णन्ति चेत् किं करोमि इति भयं भवति तस्य यः धर्ममार्गे एव गच्छति तस्मै भयं कुतः भवति तस्य मनसि भयस्य कृते अवसरः एव न भवति यतोहि तस्य कृते अभयं भवति भगवान् अभयप्रदाता भवति भगवान् अभयमार्गं दर्शयति भगवान् तादृशम् अभयम् अत्र भवति दैवीगुणे इति द्वितीयं भवति अस्माकं मनश्शान्तिः अथवा चित्तशुद्धिः इति वदामः मनश्शुद्धिः तद् आवश्यकं प्यूरिटी आफ् मैण्ड् तद् भवति दैवीगुणः इति तृतीयं भवति आत्मनियन्त्रणं स्वनियन्त्रणं दमः इति कथयामः स्वात्मनि नाम स्वस्मिन्नेव नियन्त्रणं कः यथा कर्तुं शक्नोति इन्द्रियनिग्रहः इति कथयामः तस्य दमः इति एवं कथयितुं शक्नुमः आं वदतु महोदय महोदय अत्र अभयं तु कश्चित् मनुष्यस्य आरक्षणे अपि भवितुं शक्यते वा यत्र कुत्रापि भवितुमर्हति यत्र कुत्रापि चेत् इन्सेक्यूरिटी वदति चेत् आरक्षणे तत्रापि भवितुं शक्यते तत्र तु एकस्य मनुष्यस्य दोषः अथवा एकस्य मनुष्यस्य तत्र भीतिः कस्मिंश्चित् अपरकार्य कृत्वा तस्य अकार्यं कृत्वा भीतिः न तत्र आरक्षणे भवति
किल हा निश्चयेन भवितुमर्हति एतदपि भवितुं निश्चयेन उत्तमसमये भवान् स्मारितवान् महोदय अत्रापि एकं विषयं वक्तुम् इच्छामि तत्रापि एकः विषयः अस्ति इदानीं रक्षणं नास्ति इति मत्वा भवितुमर्हति इति अत्रापि एकः विषयः अस्ति पुनः भगवानेव वदति कीदृशं कर्म करणीयं पुनः कथं करणीयम् इति वदति चेत् फलापेक्षया विना इति वदति सत्यं खलु कः श्लोकः अस्ति कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते भगवानेव वदति खलु मा फलेषु कदाचन यदि तं मार्गम् अनुसरामः कर्मण्येवाधिकारस्ते भवतः अधिकारः केवलं कर्मणि अस्ति न तु फले इति फलापेक्षा मास्तु फलापेक्षां विहाय भवान् कर्म करोतु इति भगवान् वदति यदि फलापेक्षा एव नास्ति अस्माकं तर्हि कुत्रापि अरक्षणम् इति चिन्तनमेव न भवति यतोहि रक्षणं कर्तुं भगवान् अस्ति मम समयः आगतः सन्निहितः गमनसमयः सन्निहितः तर्हि मया किं करणीयं वयं किं जानीमः समयः सन्निहितः वा न वा इति सत्यं खलु यतोहि तत्सर्वं जानाति केवलं भगवान् अतः यदि भगवद्गीतां सम्यक्तया वयं जानीमः यतोहि तत्र किं बोध्यते एतत् सर्वं मम नास्ति इदं न मम इत्येव यदि कष्टमिति आगतं दुःखम् आगतं समस्या आगता तस्य पृष्ठतः भगवान् कारणं नास्ति खलु मम रक्षणं करोति भगवान् यतोहि जन्म दत्तवान् जन्म कारणं भवति सः भगवान् मनुष्याः केवलं निमित्तमात्रमेव तिष्ठन्ति तर्हि सः जानाति मां तर्हि सः एव मां जानाति इत्युक्ते कः अर्थः सः मया सह अस्ति इत्यर्थः भगवानेव स्वयम् अस्ति चेत् तर्हि कः अत्र का भीतिः अस्माकम् इति अतः रक्षणस्य विषये वा भवतु यस्य कस्यापि विषये भवतु भयमेव नावश्यकम् अतः एव अभयप्रदाता भवति भगवान् अस्मान् रक्षयितुं वा भवतु दुष्टशिक्षणं कर्तुं वा भवतु सर्वमपि कर्तुं भगवान् जानाति स एव समर्थः इति तदर्थं सः आवश्यकः अग्रे तदेव उक्तमासीत् सेल्फ् कण्ट्रोल् कश्चित् बालः विद्यालयं गच्छन् भवति मध्ये मार्गं सः आपणं पश्यति चाकलेहादिकं भवति अथवा बेकरी पश्यति तत्र समोसा वा पफ्स् वा तादृशं किमपि पश्यति सः तस्य इच्छा भवति केक् पश्यति इच्छा भवति खादितुं सः गच्छति झटिति गच्छति धनं दत्त्वा क्रीणाति खादति इति एकः प्रकारः द्वितीयः प्रकारः भवति स एव बालः विद्यालयं गच्छति मध्याह्ने भोजनार्थं माता गृहे एव निर्मितं खाद्यं दत्तवती नाम उत्तमं आरोग्यकरं भोजनं प्रेषितवती दुग्धं प्रेषितवती भोजनसमयः समाप्तः विद्यालयः समाप्तः बालः गृहम् आगच्छति माता यदा उद्घाटयति तत्र तथैव सा यद् खाद्यं प्रेषितवती भोजनं प्रेषितवती किञ्चित् कदाचित् खादितवान् स्यात् सः अवशिष्टं तत्रैव भवति खलु तर्हि कथम् एवं भवति इन्द्रियनिग्रहं कर्तुं सः बालः न जानाति केक् तत्र रुच्युत्पादनं भवति रुचिम् उत्पादयति केक् अथवा बहिः यत् किमपि लभ्यते तद् एतदपि सत्यं खलु सामान्यतया अस्माकं मुखस्य कृते यद् रुचिकरं भवति तद् आरोग्यस्य कृते अरुचिः भवति तस्य यथा इदानीम् उक्तं केक् इति उक्तम् अथवा तैलयुक्तः पदार्थः कोऽपि भवतु खाद्यं वा भवतु तादृशं सर्वं तर्हि आरोग्यस्य कृते उत्तमं न किन्तु अतीव रुचिकरं भवति तादृशं खाद्यं तर्हि इन्द्रियनिग्रहः आवश्यकः इति तादृशस्थानेषु अपि आवश्यकः इन्द्रियनिग्रहः अग्रे सर्वविषयेषु अपि ततः आरभ्य वयं चिन्तयामः यतोहि बाल्यकाले सामान्यतया तत्रैव इच्छा अधिका भवति खलु खाद्ये भवति पुनः क्रीडादिषु भवति एवं बाल्यकाले भवति अतः बाल्यजीवनमेव नाम शिशु अवस्थायां तु शैशवे तु एकया दृष्ट्या अस्माकं विवेकः न भवति किन्तु विवेकस्य आरम्भः भवति बाल्यावस्थायां नाम किं समीचीनं न समीचीनम् इति बौद्धिकस्तरे चिन्तयितुं सामर्थ्यं न भवति किन्तु एतद् ज्ञायते एवं भवति चेत् नाम गम्यते चेत् सम्यक् अस्ति वा नास्ति वा यथा विद्यालयतः गृहं गन्तव्यं कः मार्गः समीचीनः कः मार्गः असमीचीनः इति तेन बालेन ज्ञायते यतोहि अनुभवः अस्ति तस्य अनुभवं प्राप्तवान् सः इति सर्वत्रापि अनुभवं प्राप्य नाम स्वयं प्रत्यक्ष अनुभवं प्राप्य एव अहं जानामि इति चिन्तयितुं न शक्यते पुनः अहं गच्छामि बालमेव किमर्थम् इत्युक्ते वयं वदामः पश्यतु अनुभवः प्राप्तव्यः जीवने अतः किं करणीयम् इत्युक्ते सर्वत्रापि अनुभवः प्राप्तव्यः इति अकर्म कुकर्म कर्तुं गच्छामः यतोहि अनुभवः प्राप्तव्यः खलु इति कुकर्म कर्तुं गच्छामः चेत् किं भवति तस्य फलम् अनुभोक्तव्यम् अनुभवः कुत्र प्राप्तव्यः धर्मकार्येषु अनुभवः प्राप्तव्यः इति अधर्मकार्येषु न बालं वयं किं शिशुं वा भवतु किं बोधयामः तत्र अग्निः अस्ति अतः स्प्रष्टुं न गच्छतु समीपमपि न गच्छतु अग्निः अस्ति दहति ज्वलति इति वयं वदामः यदि शिशुः चिन्तयति अरे एषः उक्तवान् पिता उक्तवान् माता उक्तवती किम् अग्निः दहति ज्वलति किन्तु अहं स्वयम् अनुभवं प्राप्तुमिच्छामि इति गत्वा स्पृशति चेत् किं भवति हस्तः दग्धः भवति अतः सर्वत्रापि स्वयम् अनुभवः प्राप्तव्यः इति न केचन अनुभवाः श्रुत्वापि प्राप्तुं शक्नुमः नाम कांश्चित् अनुभवान् तथा प्राप्तुं शक्नुमः कांश्चन अनुभवान् दृष्ट्वा प्राप्तुं शक्नुमः प्रत्यक्षतया दृष्ट्वा प्राप्तुं शक्नुमः केचन अनुभवाः अनुभूतिजन्याः एव भवन्ति स्वयम् अनुभूय प्राप्तुं शक्नुमः केचन अनुभवाः कीदृशाः भवन्ति इत्युक्ते तान् केवलं श्रुत्वा एव तदपि कथम् इत्युक्ते साक्षात् श्रुत्वा अपि न अन्यः कश्चित् उक्त्वा ततः परं वयं प्राप्तुं शक्नुमः एवम् अनुभवाः भवितुमर्हन्ति तत्र इति यथा सामान्यतया चिन्तयामः अद्य आकाशः कीदृशः अस्ति इत्युक्ते अद्य आकाशे मेघाः सन्ति इत्युक्ते कः अर्थः अद्य वृष्टिः भवेत् इति चिन्तयामः
वृष्टिः भवेत् इति चिन्तनं कुतः आगतम्? अनुभवात्। सः अनुभवः कीदृशः? कदाचित् स्वयम् अनुभूतवन्तः, कदाचित् श्रुतवन्तः, कदाचित् दृष्टवन्तः, वार्तासु वा भवतु दृष्टवन्तः, कदाचित् कश्चित् उक्तवान् स्यात् अस्माकं प्रदेशे वृष्टिः जाता, तदर्थं कथं वृष्टिः जाता इत्युक्ते तत्र मेघाः आसन् तस्मिन् काले, तदर्थं वृष्टिः जाता इति उक्तवान् स्यात्। किन्तु अनुभवः अस्ति एव। भवति महोदय। किम्? अनुमानकारणं। अनुमानकारणं नाम अनुमानप्रमाणम् इति वदति महोदय। अनुमानप्रमाणम् इति वक्तुं शक्नुमः सामान्यतया, किन्तु शास्त्रं साक्षात् अत्र न स्पृशामः वयं, यतोहि पुनः प्रमाणमिति गच्छामः चेत् तत्र पुनः दिक्परिवर्तनं भवति अस्माकं। सामान्यतया इतः वयं सारं स्वीकुर्मः, अनुमानप्रमाणमिति स्वीकर्तुं शक्नुमः, न इति न, पूर्णतया न, किन्तु अल्पप्रमाणेन स्वीकर्तुं शक्नुमः वयम् इति। तर्हि तादृशः अनुभवः भवति खलु, तादृशः अनुभवः अस्मान् किं कुत्र नयति इत्युक्ते तर्हि इन्द्रियनिग्रहः करणीयः। तर्हि चिन्तयामः, अनुभवः प्राप्तव्यः इति कारणतः अहम् आजीवनम् अनुभवः कदा समाप्यते मम प्रश्नः। तर्हि अनुभवः अस्तु, इदानीम् एवमस्ति, उद्योगः प्राप्तव्यः इत्युक्ते एजुकेशनल क्वालिफिकेशन् इति वदामः वयम्, एतावत् मिनिमं स्यात् इति वदामः वयं। UG स्यात्, आरम्भे 10मकक्षा, अनन्तरं 12कक्षा, अनन्तरं UG किमपि भवेत्, अनन्तरं PG किमपि भवेत्, सत्यं खलु? स्नातकं स्नातकोत्तरम् इत्यादिकं कुर्यात् कश्चित्, इतोपि सम्यक् चेत् तदानीम् उद्योगः लभ्यते, इतोपि समीचीन उद्योगः प्राप्तव्यः चेत् पुनः PhD इत्यादिकं कुर्यात् कश्चित् इत्यादिकं वदामः वयम्। अस्तु, तत्सर्वं भवति, चिन्ता नास्ति। तत्सर्वं कृत्वा कदा उद्योगः भवितुं, सर्वमहं पठामि, कदा उद्योगः भवितुं? तर्हि तत्सर्वं भवान् सर्वं सम्पादयति चेत् प्रायशः 30 वर्षाणि भवतः वयः भवितुमर्हति, 30 आहत्य 29-30 समये भवान् उद्योगं प्राप्तुं शक्नुयात् इति यदि वयं वदामः। तत्र एका सीमा अस्ति खलु। तर्हि 29 वा 30 वा 28 वा अथवा 31 वा एतादृश वयसि उद्योगः भवितुमर्हति इति प्रश्नः अस्ति। तत्र अध्ययनं समाप्तम् इति भवति, नाम उद्योगदृष्ट्या अध्ययनं समाप्तं। तर्हि अनुभवस्य कथं वयं समयं सीमां परिकल्पयितुं शक्नुमः? सीमानं तत्र अनुभवस्य कथं परिकल्पयितुं शक्नुमः? यत् अध्ययनस्य भवति, अध्ययनम् इत्युक्ते सामान्यतया तत्र 20 वर्षाणि इति वक्तुं शक्नुमः, अथवा 25 वर्षाणि सर्वमपि पठितुम् इच्छति चेत्। तर्हि अनुभवस्य कथं? इदानीं प्रायशः भवान् उद्योगं प्राप्य 20 वर्षाणि यावत् जीवने नाम जीवति चेत् तर्हि अनुभवं प्राप्नोति, ततः परम् अनुभवः नावश्यकः इति वदामः चेत् भवितुमर्हति वा? अनुभवः कीदृशः इत्युक्ते नेवर् एण्डिङ्ग् प्रोसेस् तद्, सत्यं खलु? मृत्युपर्यन्तमपि मरणपर्यन्तमपि अनुभवः भवति, सोऽपि अनुभवः सर्वदापि नूतनः एव भवति। कृतमेव कार्यं वयं कुर्मः, अत्र मातरः गृहिण्यः बह्व्यः सन्ति, सर्वेपि जानीमः एव, पुरुषः अपि सर्वेपि जानीमः एव, न इति न। वयं पाककार्यं कुर्मः, चिन्तयन्तु, कश्चित् अथवा काचित् वदति किम् इत्युक्ते अहम् एतद् खाद्यं बहु समीचीनतया करोमि, एतस्य पाकं बहु समीचीनतया करोमि इति वदति चेत् कः अर्थः? रुचिः तथा भवति, सम्यक् भवति इत्यर्थः। तर्हि आरम्भे प्रथमदिने यथा रुचिः आसीत् सा एव रुचिः पुनः द्वितीयदिने भवितुमर्हति वा? तथैव सर्वं पाककार्यं सर्वं तथैव कृतं, तत्र कोऽपि भेदः नासीत्, पाककार्यं सर्वं तथैव कृतं, किन्तु किमभवत्? रुचिः तत्र भिन्ना भवति। तद्वदेव किं भवति इत्युक्ते जीवनेपि तथैव प्रतिदिनं समानः अनुभवः भवितुं नार्हति। यदि कार्यं समानं स्यात् किन्तु 1% वा अथवा 0.01% वा तत्र भेदः भवति, तर्हि अतीव लघुभेदः चेदपि अनुभवः एव, तादृश अनुभवः प्राप्तव्यः इति। तर्हि अनुभवमेव प्राप्य अनन्तरम् अहं सेल्फ् कण्ट्रोल् करोमि इत्युक्ते भवितुमेव नार्हति। अतः इन्द्रियनिग्रहः कदा? तर्हि मम रिटैर्मेण्ट् अनन्तरम् अथवा मम जीवनस्य अन्तिम अवसानसमये अहं अनुभवं प्राप्नोमि, सेल्फ् कण्ट्रोल् करोमि इत्युक्ते न शक्यते। तर्हि कदा इत्युक्ते यदा विवेकं प्राप्नुमः तदारभ्य एव सेल्फ् कण्ट्रोल् आवश्यकम् इति, तदारभ्य इन्द्रियनिग्रहः आवश्यकः। यदि इन्द्रियनिग्रहं सम्यक् कुर्मः तर्हि अस्माकं मनः स्वच्छं कर्तुं शक्नुमः, चित्तशुद्धिः सम्यक् भवितुमर्हति इति। तदर्थं किम् आवश्यकं? दैवीगुणः आवश्यकः इति। अग्रे पुनः एकं मनश्शान्तिः इति वक्तुं शक्नुमः। दैवीगुणस्य लक्षणं किं? मनश्शान्तिः इत्यपि भवितुमर्हति। मनसः पुनः प्रश्नः नावश्यकः, मनसः शान्तिः कीदृशी, कथं भवति इत्युक्ते यदि धर्ममार्गे प्रवर्तनं भवति अस्माकं, तर्हि जीवने कदापि कष्टमेव न भवति। यतोहि यदि कष्टम् इति वयं यदि चिन्तयामः तद् कष्टमेव नास्ति, वस्तुतः पश्यामः चेत् सत्यं खलु? प्रपञ्चे, अस्मिन् प्रपञ्चे भगवता सृष्टः प्रपञ्चः अस्ति, एतादृशे प्रपञ्चे कष्टं समस्याः इति कथं भवितुमर्हति इति यदि आगत, यतोहि कष्टम् अथवा समस्याः इति कां वक्तुं शक्नुमः? यस्य परिहारः एव नास्ति तद् इति वक्तुं शक्नुमः सामान्यतया। किन्तु जीवने परिहारः नास्ति वा? अस्त्येव खलु, सर्वेषां परिहारः अस्ति। परिहारमार्गः कुत्र उक्तः इत्युक्ते भगवद्गीतायाम् उक्तः अस्ति, अस्माकं ग्रन्थेषु उक्ताः सन्ति, ते सर्वेपि अस्माभिः द्रष्टव्याः, चिन्तनीयाः इति। एतत् सर्वं कुत्र? एतत् सर्वं कीदृशः गुणः इत्युक्ते दैवीगुणः भवति इति। अतः किं, कथम् अस्माभिः जीवनं करणीयम् इत्युक्ते सर्वदापि यथा आङ्ग्लभाषायां वदामः चेत् किं, स्टे स्टेडी ड्यूरिङ्ग् प्राब्लम्स् इति कथयामः। समस्याः यदा आगच्छन्ति तस्मिन् समये धावनं न। कथम् इत्युक्ते समस्याः सन्ति चेत् तत्र समस्यानां पुरतः अस्माभिः स्थातव्यम् इति। अतः किं, डोण्ट् पैनिक् आर् एक्ट् इम्पल्सिव्ली। यदि समस्याः इति चिन्तयामः तर्हि कथम् अस्माकं जीवनं स्यात् इत्युक्ते समस्याः सन्ति, कष्टमस्ति इति खेदः वा दुःखं वा अथवा क्रोधः वा न प्रकटनीयः। यथा सामान्यतया वदामः, प्रायशः पूर्वतनसत्रेषु अपि उक्तं स्यात्, किम् इत्युक्ते अतीव क्रोधे, अतीव सन्तोषे, अतीव दुःखे कोऽपि निर्णयः न स्वीकरणीयः इति। तथा जीवनं स्यात्।
तस्य इतोपि एकः अर्थः भवितुमर्हति। तर्हि निर्णयः स्वीकरणीयः इत्युक्ते कदा? तस्मिन् समये क्रोधदुःखादिकं न स्यात्, सन्तोषादिकं न स्यात् इति अस्ति। इत्युक्ते कः अर्थः? इन्द्रियनिग्रहः तत्रैव जातः खलु। कस्मिन् मया अमुकक्षेत्रे अथवा अमुकस्पर्धायाम् अमुकक्रीडायां विजयः प्राप्तः। विजयः प्राप्तः, अस्तु प्राप्तः, परिश्रमः कृतः, अतः प्राप्तः। न तत्र पराजयः प्राप्तः। तस्य अर्थः, अरे पराजयः प्राप्तः, दुःखं किमर्थं? पराजयः प्राप्तः, अस्तु पुनः प्रयत्नः करणीयः, तावदेव। तस्य अर्थः एव खलु। यदि पराजयः प्राप्तः इत्युक्ते कः अर्थः? पुनः प्रयत्नः करणीयः इति। भवान् पुनः प्रयत्नं करोतु, तदानीं किमर्थं न सिद्ध्यति इति। एवं तदर्थं दैवीगुणः आवश्यकः सम्पूर्ण अस्माकं जीवने इति। अग्रे इतोपि एकः विषयः भवति। मध्ये यदि कोऽपि किमपि प्रष्टुमिच्छति चेत् प्रष्टुं शक्नोति, नो चेत् म्यूट् कुर्वन्तु कृपया। अग्रे इतोपि एकः विषयः अस्ति। वयम् इतः इतोपि एकं प्राप्तुं शक्नुमः। किम् इत्युक्ते दैवीगुणेभ्यः अस्माकं बिहेवियर् नाम मोरल् बिहेवियर् प्राप्तुं शक्नुमः इतः इति। यथा सत्यम्, अहिंसा, अक्रोधः, दया, एतादृशं गुणं वयं प्राप्तुं शक्नुमः दैवीगुणेभ्यः। तर्हि सामान्यजीवने एतेषां लाभः कथं भवितुमर्हति? अन्यत् किमपि न, सरलमस्ति। सत्यम् इत्युक्ते अतीव नाम महाकार्यमिति न। तत्सर्वं कथं साधयितुं शक्नुमः? तपः आचरणीयम् इति न। कथम् इत्युक्ते सामान्यजीवने सम्भाषणेषु सत्यमेव सर्वदा वदामः। पुनः अस्माकं जीवने एव सामान्यजीवनं प्रतिदिनम् अस्माकं यद् जीवनं भवति तत्र अन्येभ्यः हानिं न जनयामः। मनुष्याः वा भवन्तु, जन्तवः वा भवन्तु, प्राणिनः वा भवन्तु, हानिं न जनयामः। चिन्तयन्तु, मार्गे गच्छन्तः भवामः, पिपीलिकाः गच्छन्ति, वयं सर्वे जानीमः। पिपीलिकाः पश्यन्तु, पिपीलिकानां तत्र कथमित्युक्ते शैली कीदृशी अस्ति? गमनशैली। पङ्क्तौ गच्छन्ति, पश्यन्तु, वयं गच्छामः, अस्माकं कृते बाधं न जनयन्ति पिपीलिकाः तत्र। तर्हि वयं किमर्थं तेषां जीवने बाधं जनयामः? गमनसमये अत्र पिपीलिकानां पङ्क्तिः अस्ति, अहं नाशयित्वा गच्छामि इति मनः न स्यात्। पिपीलिकाः गच्छन्तु नाम यथा अस्माकं जीवनम्, अस्माकं कृते स्वातन्त्र्यमस्ति जीवितुं, तद्वदेव प्राणिनां कृतेपि अस्ति खलु, जन्तूनां कृतेपि अस्ति खलु इति। अतः किम् इत्युक्ते एतादृशं जीवनम् अस्माकं स्यात् इति। पुनः किं? दानं नाम किम् इत्युक्ते इदं न मम इति विचिन्त्य दानं करणीयं। दानसमये एतद् यच्छन्नस्मि, एतस्य मनसि एतद् स्यात्, सर्वदापि एषः स्मरेत् इति चिन्तनं न स्यात् इति। किम् इत्युक्ते अहम् अद्य एतद् ददामि, एतस्मै दानं करोमि, अग्रिमवर्षे मम कृते एषः दद्यात् इति चिन्तनं भवति चेत् दानमिति वक्तुं शक्नुमः वा? दानमिति कथम् आगतं? ददाति इति कारणं। ददाति इत्युक्ते कथं भवति? ददाति इत्युक्ते पूर्णमनसा ददाति इत्यर्थः। पुनः तत्र प्रतिफला अपेक्षा न भवति, प्रतिस्वीकरण अपेक्षा न भवति, पुनः दद्यात् इति चिन्तनं न भवति। दानमित्युक्ते सेल्फ्लेस्नेस्, दानमित्युक्ते स्वार्थबुद्धिः न भवति, निस्वार्थभावनया दद्यात्, फलापेक्षा न स्यात्, तादृशी बुद्धिः स्यात्। तादृशी बुद्धिः भवति सद्गुणेभ्यः, तादृशी बुद्धिः भवति दैवीगुणेभ्यः इति। पुनः त्यागः, साक्रिफैस् इति वदामः, त्यागः, एषः अपि गुणः दैवीगुणः एव इति। त्यागः इत्युक्ते यथा माता त्यजति, मातुः त्यागः सः कीदृशः इत्युक्ते श्रेष्ठः एव इति। जीवने वयं चिन्तयितुमपि न शक्नुमः खलु, यतोहि कल्पनां कर्तुमपि न शक्नुमः। वयं वदामः, वयं मातुः त्यागः श्रेष्ठः अस्ति, माता एवं करोति, तद् करोति, सर्वं वदामः वयं। वयं तस्मिन् स्थाने यदि भवेम तर्हि किं वयं तादृशं त्यागं कर्तुं शक्नुमो वा? तदस्माभिः चिन्तनीयम्। भगवान् अस्माकं कृते इदानीं माता अस्ति, तर्हि यथा अस्माकं जननी भवति, जनन्याः त्यागः श्रेष्ठः भवति, न इति न, तत्र श्रेष्ठः एव, श्रेष्ठत्वं त्यागस्य भवत्येव। तद्वदेव भगवान् अपि त्यागं करोति खलु अस्माकं कृते। कीदृशत्यागः भवति तत्र? अस्माकं वयं यं दोषम् आचरामः सर्वत्रापि एषः मम पुत्रः, एषा मम पुत्री इति भगवतः मनसि भवति, चिन्तयति, तथापि अस्माकं पालनं पोषणं करोति। सा त्यागभावना अस्ति खलु, सापि श्रेष्ठा अस्ति। एषा भारती अस्ति खलु, भारताम्बा अस्ति, भारतमाता अस्ति, तस्याः त्यागः श्रेष्ठः एव खलु। एषा भूमिः अस्ति, पृथिवी अस्ति, अस्माकं कृते यत्र कुत्रापि यस्मिन् कस्मिन् वा देशे भवेम वयं, अस्माकं कृते स्थानं कल्पितवती एषा पृथिवी, तस्याः त्यागः श्रेष्ठः एव खलु। एतादृशत्यागभावना अस्माकं मनसि अपि स्यात्। त्यागबुद्ध्या दानं कुर्मः। कस्यचित् कृते धनम् आवश्यकम्, अनिवार्यमस्ति जीवनं कर्तुं, तस्मै धनं दद्मः चेत्, 100 रूप्यकाणि धनं दद्मः चेत्, तत्र अहं 100 रूप्यकाणि ददामि अद्य, श्वः अथवा अग्रिमसप्ताहे अग्रिममासे एषा प्रत्यर्पयेत्, अथवा अग्रिमवर्षे अग्रिममासे मम कृतेपि एवमेव अन्यः कश्चित् दद्यात्, अथवा अहम् इदानीं 100 रूप्यकाणि ददामि, कक्षायां मम गुरुः उक्तवान् आसीत् किं, प्रतिकर्म अपि तस्य फलं भवति, अतः अहं 100 रूप्यकाणि ददामि इत्युक्ते मम अकौण्ट् अस्ति खलु, कुत्र अकौण्ट्? भगवतः समीपे मम अकौण्ट् अस्ति, तत्र क्रेडिट् भवति, इण्ट्रेस्ट् अपि भवति, अतः 100 रूप्यकाणां अहं दानं कृतवान् इति तत्र सः लेड्जर् मध्ये एण्ट्री करोति। कथं करोति? एषः 100 रूप्यकाणि दत्तवान्, अतः तस्य इण्ट्रेस्ट् अपि योजयित्वा 150, तथा भावना न स्यात् इति। अतः निस्वार्थभावनया दानं कुर्यात्, तदानीं त्यागः अपि भवति, तत्र त्यागः स्यात्। तद्वदेव अग्रे इतोपि किं वदामः इत्युक्ते ह्यूमिलिटी इति कथयामः, नाम अतिमानिता न स्यात् इति। नातिमानिता इति वक्तुं शक्नुमः। नाम किम् इत्युक्ते मम कृते एतदेव आवश्यकं, मम अहङ्कारादिकं न स्यात् इति, अहमेव श्रेष्ठः अत्र,
सः निकृष्टः अस्ति, मम पुरतः कोऽपि नास्ति, एतद् कार्यम् अहमेव कर्तुं समर्थः, मां विहाय अन्यस्मिन् कस्मिन्नपि योग्यता नास्ति इत्यादि चिन्तनं न स्यात्। यतोहि एतद् जीवनं जन्म प्राप्तवन्तः इति कारणतः अस्माकं जीवनं चलति अत्र। यदि अहम् अस्मिन् प्रपञ्चे न भवामि चेत् प्रपञ्चः न चलति वा? प्रपञ्चस्य कृते, भूमेः कृते, पृथिव्याः कृते 0.00001% अपि तत्र भेदः न भवति। भवान् जन्म प्राप्तवान् चेत् भवान् जीवतु, तावदेव इति। अतः किमित्युक्ते अहङ्कारादिकं न स्यात्। निरहङ्कारं जीवनं यदि यापयामः, वयं त्यागमयं जीवनं यापयामः, दानादिधर्मं कुर्मः, तादृशं जीवनं यापयामः, तर्हि सुखकरं भवति। कौशलं कुत्र भवति? तत्रैव इति। जीवनं कथं, जीवनस्य निर्वहणं कथं करणीयम् इति एतत् सर्वं बोधयति इति। पुनः यद् वयं जानीमः एव, क्षमा, मार्दवम् अथवा ह्रीः, धीः, बुद्धिः इत्यर्थः, एतत् सर्वम् अस्माकं जीवनस्य कृते मार्गदर्शनं करोति इति। मानसिकशान्तिः, अन्येषां कृते गौरवदानम् अथवा आध्यात्मिकचिन्तनं, पुनः स्वातन्त्र्यं कथं, कीदृशम् इत्युक्ते स्वातन्त्र्यमस्ति, हरि ओं मम स्वातन्त्र्यमस्ति, वाक्स्वातन्त्र्यमस्ति इति कृत्वा अहं यथेष्टं वदामि चेत्, अन्येषाम् अहं वदामि, कश्चित् भवति वदामि मम वाक्स्वातन्त्र्यमस्ति इति उक्त्वा भवान् निकृष्टः, भवान् एकमपि कार्यं सम्यक् कर्तुं न जानाति, भवान् कीदृशः भवत्, भवतः परिवारे सर्वेपि एतादृशः इत्यादिकं निन्दां करोमि चेत् तद् समीचीनं न, तद् धर्म कार्यमपि न इति। स्वातन्त्र्यं कीदृशं स्यात् इत्युक्ते अन्येषां कृते समस्याजनकं न स्यात्, तादृशं तद् भवति वस्तुतः स्वातन्त्र्यं। सत्यं खलु, सर्वेषां स्वातन्त्र्यं तत्रैव भवति। यदि मम स्वातन्त्र्येण अन्यः कश्चित् दुःखं प्राप्नुवन्नस्ति, अन्यः कश्चित् समस्यां प्राप्तवान्, कष्टं प्राप्तवान्, तर्हि तद् कथं स्वातन्त्र्यं भवितुमर्हति? स्वातन्त्र्यम् इत्युक्ते सर्वेषां कृते सुखं स्यात्। सर्वेषां कृते सुखं कदा भवति? यदा समस्याः न भवन्ति जीवने, समस्या इति चिन्तनमेव न भवति, तदानीमेव भवितुमर्हति इति। तत्सर्वं कुतः लभ्यते? तत्सर्वं दैवीगुणतः लभ्यते। एवं दैवीगुणस्य पुनः आसुरीगुणस्य च भेदम् अस्मिन् अध्याये द्रष्टुं शक्नुमः वयं। किञ्चित् श्लोकं पठामः एकवारम्, अनन्तरम् एतस्य एव अन्वर्तनम् अग्रिमकक्षायामपि कर्तुं शक्नुमः। श्रीभगवानुवाच, भवन्तः अपि मनसि एव वक्तुं शक्नुवन्ति, पठितुं शक्नुवन्ति इति न, पठन्तु इत्येव मम प्रार्थना। श्रीभगवानुवाच, अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमत आशुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते न सत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम्
अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते अशुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बुद्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् अस्मिन् सत्रे एतावत्पर्यन्तं वयं पठामः। अग्रिमसत्रे एतस्य अनुवर्तनं कुर्मः। इदानीं अस्य सत्रस्य समापनम् अत्रैव कुर्मः वयम् इदानीं। सर्वेषां कृते पुनः धन्यवादाः। अग्रिमसत्रे धन्यवादाः आचार्य। धन्यवादाः। धन्यवादाः आचार्य। नमस्कार।